Namaskar. Me and Amrita are here at Uttar Chidambaram of Maharashtra, that is Nataraja Mandir at Satara. We are very happy to wish you all a happy Shivratri on this occasion. ॐ महाप्राणदीपं शिवं शिवं महोङ्काररूपं शिवं शिवम् अद्वैतभास्करम् अर्धनारीश्वरं हृदयङ्गमं चतुर्गतिसङ्गमं पञ्चभूतात्मकं षट्शत्रुनाशकं सप्तस्वरेश्वरम् सिद्धीश्वरम् नवरसमनोहरम् दशदिशासुरिबलम् एकादशोज्ज्वलम् एकनाथेश्वरम् प्रस्तुतिवशङ्करम् प्रणतजनकिङ्करम् दुर्जनभयङ्करम् सज्जनशुभङ्करम् प्राणिभवतारकम् प्रकृतिहितकारकम् भुवन भव्य भवदायकम् भाग्यात्मकम् रक्षकम् ईशं सुरेशं ऋषेशं परेशं नटेशं गौरीशं गणेशं भूतेशं महामधुर पञ्चाक्षरी मन्त्रमार्षं महाहर्षवर्ष प्रवर्षं सुशीर्षम् नमो हराय च स्वरहराय च पुरहराय च रुद्राय च भद्राय च इन्द्राय च नित्याय च निर्नित्याय च महाप्राणदीपं शिवं शिवं भजे मञ्जुनाथं शिवं शिवं डम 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 डक्कादिनाद नवताण्डवाडम्बरं तद्धिम्मि दगधिम्मि दिद्धिम्मि धिमि धिम्मि संगीत साहित्य सुमकमलबम्बरम् ओंकार घ्रींकार श्रींकार ऐंकार मंत्र बीजाक्षरं मंजुनाथेश्वरं ऋग्वेद माध्यम यजुर्वेद वेद्यं सामप्रगीतम् अथर्व प्रभातं पुराणेतिहासं प्रसिद्धं विशुद्धं प्रपञ्चैकसूत्रं विरुद्धं सुसिद्धं नकारं मकारं शिकारं वकारं यकारं निराकार साकार सारं महाकालकालं महानीलकण्ठं महानन्दनन्दं महाटाटहासं जटाजूटरङ्गैकगङ्गा सुचित्रं ज्वलन्रुद्रनेत्रं सुमित्रं सुहोत्रं महाकाशभासं महाभानुलिङ्गम् महाभर्तृ